ओम सीताराम। ओम श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभो विष्णवे नमः। समस्त भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभो विष्णवे। वैशंपावाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेवं दैवतं लोके किं च भक्त्येकं परायणं स्तुवन्तः कं कर्मर्चन्तः प्राप्नुयुर्मानुमाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जन्तु जन्म संसार बंधनात्। विष्णुवाच। जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातियो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यभक्त्या पुण्डरीकाख्यं स्तवेरर्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां को व्याहतिता। यथा सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयन्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिचितानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभुभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषसाक्षी क्षेत्रज्ञक्षरो एव च। योगयोगविदां प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणोर्भूतादिरव्ययः सम्भवो भावनभर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराख्यो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मदप्रभुः विश्वकर्मा मनुस्तष्टा स्तविष्टः स्तविरो अग्राह्यः शाश्वत कृष्णो लोहिताख्यः प्रदर्दनः प्रभुतः श्रीककुब्धाम पवित्रं मंगलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वा मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अधः सर्वेश्वरः सिद्धः सिद्धि सर्वाद्युरच्युतः वृषाकप्रमेयात्मा सर्वयोग विनिश्रितः वसुर्वसुमनः सत्यः सम्मात्मा संमितः समाः अमोघः पुंडरीकाख्यो वृषकर्मा वृषाकृतिः रुद्रबहु शिरा बभ्रो विश्वयोनिषु चिश्रवाः अमृतः शाश्वतः स्थाणोर्पारो महातपः सर्वगः सर्वविद्वानो विश्वक्षेनो जनार्दनः वेदो वेदविदव्यंगो वेदांगो वेदविद कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्विहो चतुर्दंष्ट्रः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजाः अनघो विजयेता जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः श्रुतिरार्जिताः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमाः
वेद्यो वेद्यः सदा योगी वीरः माधव मधुः अतीन्द्रियो महामायो महोत्साहः महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्दस्य वपु श्रीमान् मेयात्मा महादृग्दृक् महेश्वासो महीभर्ता श्रीनिवास शतांगतिः अनिरुद्ध सुरानंदो गोविंदो गोविदांगपतिः मरीचिर्द मनोहंस सुपर्णो भुजगोत्तमाः हिरण्यनाभ सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता अमृत्युः सर्वदृक्सिंहः संधाता संधिमास्तिरः अजोदुर्मर्षणाशास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यपराक्रमः निमिषो निमिषाशुग्रीवी वाचस्पतिरुदारधिः अग्रणिग्रमणि श्रीमान्यनेता समीरणाः सहस्रमूर्ध विश्वात्मा सहस्रख्य सहस्रपात् आवर्तनो निवृत्तात्मा संवृताः संप्रमार्तनाः अह संवत्सको वह्निः रनिलो धरणिधराः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभोग्विदुः सत्कर्ता सत्कृतः साधुर्धन्यो नारायणो नराः असंख्ययो प्रमेयात्मा विशिष्टः शिष्टकृच्छिचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदाः सिद्धिसाधनाः वृषा हि वृषभो विष्णुर्वृष पर्वा वृषोदराः वर्धनो वर्धमानश्च विविक्ताः श्रुतिसागराः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुरो वसुः नैकरूपो बृहद्रुपः शिविविष्टः प्रकाशनाः ओजस्तेजो द्युतिधराः प्रकाशात्मा प्रतापनाः रुद्धः ऋद्धः स्पष्टाक्षरो मंत्रश्चंद्रा शुभास्करद्युतिः अमृतंशु भवो भानुः शशबिन्दुः सुरेश्वराः औषधं जगतः सेतुः सत्यधर्मपराक्रमाः भूतभव्य भवन्नाथः पवनः पावनो नलाः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतियुगावर्तो नैकमायो महाशनाः अदृश्य व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टाः शिष्टष्टाः शिखंडी नहुषदृशाः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधराः अच्युताः प्रथितः प्राणः प्राणदो वासवानुजाः अपंनिधिरधिष्ठानः मप्रमत्तः प्रतिष्ठिताः स्कंदः स्कंदधरो धूर्यो वरदो वायुवाहनः वासुदेव बृहद्भानु राधिदेवः पुरंदराः अशोकस्तारणस्तारः शूरः शौर्यर्जनेश्वराः अनुकूलः शतावर्तः पद्मनिवेक्षणाः पद्मनाभो रविन्द्राक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धवृद्धात्मा महाख्यो गरुडध्वजाः अतुलः शरीरो भीम समयज्ञो हवेर्हरिः सर्वलक्षणलक्षणो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितमार्गो हेतुदामोदरासः महीधरो महाभागो वेगवान् मितासनाः उद्भवः क्षवणदेवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवाः परर्धिः परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः भीम राम विराम विरजो मार्गोनेयो नयः वीरः शक्तिमतांश्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तोरावायुरधोक्षयः ऋतु सुदर्शन काल परमेष्टि परिग्रह ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्रह संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तार स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोनर्थो महाकोशो महाभोगो महाधना अनिर्वीणः स्तविष्टो ऊर्ध्वमयूपो महामकाः नक्षत्र नेमि नक्षत्री क्षम क्षम समीहना यज्ञयुजो महेज्यश्च क्रतुः शत्रं शतांगतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रताः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः
स्वापनः सर्वस्वव्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वराः धर्मगुभ धर्मकृधर्मी सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांशो विधाता कृतलक्षणाः गावस्ति नेमिः सत्त्वस्थाः सिंहोभूत महेश्वराः आदिदेवो महादेवो देवेशो देवभृत् गुरुः उत्तरो गुपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूत भृद्भोक्ता कपीन्द्रो भूरिदक्षिणाः सोमोपो मृतपा सोमः पुरुजित पुरुषोत्तमः विनयो जय सत्त्वसन्धो दासार्हः सात्वताङ्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमाः अम्भोनिधिरनन्तात्मा महोदधिशयन्तकाः अजो महार्हः स्वभाव्यो जितामित्रः प्रमोदनाः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमाः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदासङ्गो जितः कृष्ण दृढः सङ्कर्षणोच्युताः वरुणो वारुणो वृक्षः पुष्कराख्यो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशु द्रविणो सुधन्वा खण्डपरशो दारुणो द्रविणप्रदाः दिविस्पुक् सर्वदृग्व्यासो वाचस्पतिरयोनिजाः त्रिशमासामगसाम निर्वाणं भेषजं भिषग् संन्यासः त्रिशमः शान्तो निष्ठासन्तिः परायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयाः गोहितो गोपतिर्गुप्ता वृषभाख्यो कृष्ण वृषप्रियाः अनिर्वर्ति निवृत्तात्मा संक्षेप्ता खेमकृच्छिवाः श्रीवत्सवख्या शिवासः श्रीपतिः श्रीमताङ्बराः श्रीधः शेषः श्रीनिवासः श्रीनिधि श्रीविभावना श्रीधरः श्रीकराशयः श्रीमाङ्गलोकत्रयाश्रयः संक्षेप्ता खेमकृच्छिवाः श्रीवत्स वक्षः श्रीवासः श्रीपतिः श्रीमताङ्बराः श्रीधः शेषः श्रीनिवासः श्रीनिधि श्रीविभावनाः श्रीधरः श्रीकराश्रयः श्रीमाङ्गलोकत्रयाश्रयः सख्यः सङ्गः सतानन्दो नन्दे ज्योतिर्गणेश्वराः विजितात्मा विधेयात्मा सत्कीर्तिच्छन्नसंशयाः उदीर्णाः सर्वतश्चक्षु रनिशाः शाश्वतस्थिराः भूषयो भूषणभूषि भूतिर्विशोकाः शोकनाशनाः अर्चिष्मानार्चिता कुम्भो विशुद्धात्मा विशोधनाः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमाः कालनेमिनिहावीरः शौरीशूरजनेश्वराः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहारी कामदेवः कामपालः कामिकान्तः कृतागमाः अनिर्दस्य वपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनाः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियाः महाक्रमो महाकर्मा महातेजा महोरगाः महाक्रतुर्महायज्ञी यज्वा महायज्ञो महाहवी स्तव्यस्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियाः पूर्णः पूरयिता पुण्यकीर्तिरनामयाः मनोजवस्तीर्थकरो वसुदेता वसुप्रदाः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणाः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनाः भूतवासो वासुदेवो सर्वासु निलयो नलाः दर्पः दर्पदो दृप्तो दुद्धरोथा पराजिताः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननाः एकोनैकः सबः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलाः सुवर्णवर्णो हिमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशिरचलश्चलाः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधोधन्यः सत्यमेधाधराधराः तेजो
वृषोद्युतिधराः सर्वशस्त्रभृतांबराः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजाः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विधेयकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमाः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरार्यः शुभांगो लोकसारंगाः सुतंतुस्तंतुवर्धनाः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमाः उद्भवः सुंदरा सुंदो रत्ननाभः सुलोचनाः अर्कोवाच सनाशृंगी जयंताः सर्वबीजयी सुवर्ण बिंदुरक्षभ्यः सर्वभागीश्वरेश्वराः महारथो महागर्तो महाभूतो महानिधि कुमुदाः कुंदरा कुंदा पर्जन्यो पावन नीलः कुमुदाः कुंदरः कुंदः पर्जन्यः पावनो नीलाः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रता सिद्धः शत्रुजित् शत्रुतापनाः नेग्रोधो दुम्बरसोत्थ स्थाणुरन्ध्र निषूदनाः सहस्रार्ची सप्तजिह्वः सप्तधाः सप्तवाहनाः अमूर्तिरनघोचिन्तो भयकृत् भयनाशनाः अणुबृहत् कृशः स्थूलो गुणभ्रूनिर्गुणो महान् अणुर्बृहत् कृशः स्थूलो गुणं भ्रूनिर्गुणो महान् आधृताः सोद्धृताः स्वास्यः प्राग्वंशो वंशवर्धनाः भारभृत्कथितो योगी योगिशाः सर्वकामदाः आश्रमः श्रवणाचामः सुपर्णो वायुवाहनाः धनुर्धरो धनुर्वेदो दंडो दम इतादमाः अपराजितः सर्वशः नियंता नियमो यमाः सत्ववान सात्विकः सत्यः सत्यधर्मपरायणाः अभिप्रायः प्रियारोह प्रियकृत प्रीतिवर्धनाः विहाय स गतिर्ज्योतिः सुरुचिर्हृत् भुग्विभुः रविर्विरोचना सूर्य सविता रविलोचनाः अनंत हुतु भुग्भोक्ता सुखदो नैकरोग्रजाः अनिर्वीणाः सदामर्षि लोकाधिष्ठानमद्भुताः सनातनतमाः कपिलाः कपिरप्याः स्वस्तिदः स्वस्ति भुक् स्वस्ति दक्षिणाः अवरोद्रः कुण्डलिचक्री विक्रमयोर्जितशासनाः शब्दातिगः सप्तशाः शिशिरः सर्वरीकराः अक्रूराः पेशलोदख्यो दक्षिणाः क्षमिणांबराः विद्योतामो विताभयाः पुण्यश्रवणकीर्तनाः उत्तारणो दुष्कृतिः पुण्यदुःस्वप्ननाशनाः वीरहाराक्षणाः सन्तो जीवनाः पर्यवस्थिताः अनन्तो रूपनन्त सिद्धितमन्योर्भयापहाः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशाः अनादिभूतो भो लक्ष्मी सुवीरो रुचिरांगदाः जननो जन्मजन्मादि भीम पराक्रमाः आधार निलयोधात् जननो जन्मजन्मादिर्भीमो भीम पराक्रमाः आधार निलयोधाता पुष्पहासः प्रजागरः उद्योगः सत्पथाचारः प्राणदः प्रणवापणाः प्रमाणं प्राणनिलयाः प्राणभृत् प्राणजीवनाः तत्त्व विधेकात्मा जन्म मृत्यु जरातिगाः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञं पतिर्यज्ञ यज्ञज्ञो यज्ञमाहनाः यज्ञभृत् यज्ञभुग् यज्ञसाधनाः यज्ञात्कृत यज्ञगुह्य मन्मनोन्माद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनाः देवकीनन्दनषष्ठा क्षितिशः पापनाशनाः शंखभ्रूनंदकी चक्री सर्गधन्वा गदाधराः रथंगपाणिरक्षभ्यः सर्वप्रहारणायुधः ओम सर्वप्रहारणायुध ओम नमः इति हरि।